हरि ओं सर्वेषां नमस्कारः। श्रीमान् डॉक्टर HR विश्वासः संस्कृत संभाषण आंदोलनस्य आरंभकालात् तत्र सेवारतः, साहित्यक्षेत्रे अपि दीर्घकालात् कृषिं कुर्वन् अस्ति। विशिष्य आधुनिक संस्कृत साहित्ये महतीं रुचिं वहता एतेन अनेकेषु प्रकारेषु पञ्चदशाधिकाः ग्रन्थाः रचिताः। अनेके ग्रन्थाः संस्कृत भाषया अनूदिताश्च सन्ति। द्विवारं केन्द्र साहित्य अकादमी पुरस्कारं प्राप्तवान्। SL भैरप्पवर्यस्य आवरण नामकस्य उपन्यासस्य संस्कृत अनुवादः, एवमेव मार्जालस्य मुखं दृष्टम् इति नाटकस्य कृतेपि बालसाहित्य पुरस्कारः प्राप्तः। कर्नाटके चिक्कमंगलूरे जनपदे जन्म प्राप्तवान्। बेंगलूर विश्वविद्यालयात् स्नातकोत्तर पदवीं प्राप्तवान्। कुवेम्पु विश्वविद्यालयात् डॉक्टरेट पदवीमपि अधिगतवता एतेन महोदयेन। तिरुपतिस्थात् राष्ट्रीय संस्कृत विश्वविद्यालयात् वाचस्पतिः डीलिट् उपाधिः अपि एतेन अधिगतः। अद्य महोदयः अस्माभिः सह वर्तते। तेन सह संभाषणं कुर्मः। सौहृद संभाषणं संस्कृत वाराघोषस्य अंकतया किंचित् समयं संभाषणं कुर्मः। नमस्ते श्रीमन् विश्वास महोदयः। नमो नमः। चिक्कमंगलूर जनपदे जन्म प्राप्तवान्। बाल्यकालस्य विषये प्रथमं पृच्छामि। माता पिता एवमेव प्राथमिक शिक्षणं, जन्म ग्रामस्य विषये च किञ्चित् वदति वा? सन्तोषः। कर्णाटके चिक्कमगळूर जनपदे शृङ्गेरी क्षेत्रतः प्रायः 30 किलोमीटर् दूरे कोप्प उपमण्डले हुत्तिनगद्दे इति कश्चन ग्रामः। तत्र मम जन्म अभवत्। मम मातुः नाम ललितम्मा इति, पितुः नाम रामय्यः इति। मम प्राथमिकं शिक्षणं तत्र मम ग्रामे एव प्रवृत्तं। तदनन्तरं सप्तमकक्ष्यायाः अध्ययनं कर्तुम् अहम् अन्यं ग्रामं गतवान् आसम्। तथैव बन्धूनां गृहे वासं कुर्वन् अहं प्रौढशाला शिक्षणं नाम दशमकक्षापर्यन्तं शिक्षणं समापितवान्। तदनन्तरं +2 इति यत् वदन्ति इंटर्मीडियेट् शिक्षणार्थम् अहं गतवान् अपि आसम्, किन्तु केनचित् कारणेन अहं तत्र विफलः जातः। तद् लाभाय एव अभवत् इति अहम् इदानीमपि चिन्तयामि। तदनन्तरं संस्कृतमेव पठनीयम् इति निर्णयं कृत्वा पठितुं न गतवान्। गृहे आर्थिकस्थितिः दुर्बला आसीत्। अतः मम पिता मां संस्कृताध्ययनार्थम् उडुपि क्षेत्रं प्रेषितवान्। तत्र श्रीमन्मध्वसिद्धान्तप्रबोधिनी संस्कृतमहापाठशाला इति नाम्ना संस्कृतमहाविद्यालयः अस्ति। तत्र अहं 5 वर्षाणि स्थित्वा अध्ययनं कृतवान्। तत्र काव्यं, साहित्यं, पुनः विद्वत्पूर्वार्थः इति कथ्यते, डिग्री लेवल तादृश शिक्षणम् अहम् उडुपि नगरे प्राप्तवान्। संस्कृत भारत्या सह संपर्कः कदा अभवत्? एवमेव संस्कृत संभाषण आंदोलनेन सह संपर्कः, तदर्थं प्रेरकः कः आसीत् अथवा प्रेरकाः के आसन्, किञ्चित् वदति वा? क्षम्यताम्। यथा मया पूर्वम् उक्तम्, अहं संस्कृत अध्ययनार्थम् उडुपि नगरम् आगतवान् आसम्। 5 वर्षाणि तत्र
अध्ययनं कृतवान्। तत्र अन्तिमे वर्षे तन्नाम 2020-तमवर्षे मम चमू कृष्णशास्त्री महोदयस्य परिचयः जातः। तस्मिन्नेव वर्षे कृष्णशास्त्री इत्यादयः केचन मिलित्वा संभाषण आन्दोलनम् आरब्धवन्तः आसन्। तदा एव शास्त्री महोदयस्य मम परिचयः जातः। सः भवानपि बेङ्गळूरुनगरम् आगच्छतु, अस्माभिः सह पाठनम्, अस्माभिः सह संस्कृतकार्यं करोतु, तेन सह भवान् अग्रे इच्छति चेत् अधिकं पठितुमपि अवसरं कल्पयिष्यामः इति उक्तवान् आसीत्। अतः तस्मादेव प्रेरितः सन् अहं चमुकृष्णशास्त्री महोदयेन सह बेङ्गळूरुनगरम् आगतवान्। तैः सह सम्भाषण आन्दोलनकार्ये आत्मानमपि योजितवान्। एवमेव संस्कृत संभाषण आंदोलन कार्यकरणसमये तस्मात् कार्यात् बहिः बहवः प्रेरणां दत्तवन्तः। तेषां विषये उदाहरणार्थम् अजित कुमार महोदयः, कृष्णपाजी महोदयः, सूर्यनारायण राव इत्येतेषां विषये किञ्चित् उत्तमम्। 2020-तमे वर्षे अहं बेङ्गळूरुनगरम् आगतवान्। संस्कृत संभाषण आन्दोलनेन सह आत्मानं योजितवान्। तदा वस्तुतः हिंदू सेवा प्रतिष्ठानस्य संस्कृत विभागरूपेण अस्माकं कार्यम् आरब्धम् आसीत्। हिंदू सेवा प्रतिष्ठानं नाम तादृशी काचित् संस्था या युवती युवकान् स्वीकृत्य तेभ्यः प्रशिक्षणं दत्वा तान् कार्येषु नियोजयति। न्यूनातिन्यूनं 3 वर्षाणि तैः कार्यं करणीयम्। तस्याः संस्थायाः संस्कृतविभागरूपेण अस्माकं कार्यम् आरब्धम्। तस्याः संस्थायाः निर्देशकः आसीत् श्रीमान् अजितकुमार महोदयः। अहं वस्तुतः ततः महती प्रेरणां प्राप्तवान्। सः तस्मिन्नेव काले विषयद्वये इंजीनियरिंग पदवीं प्राप्तवान् आसीत्। तस्य अत्यन्तं व्यापिका दृष्टिः आसीत्। समाजे सर्वं सः सम्यक् पश्यति स्म। समाजस्य सेवा करणीया इति तस्य महती इच्छा आसीत्। महत् कौशलमपि आसीत्। ये युवती युवकाः स्वीकृताः भवन्ति ते सेवाव्रतिनः इति कथ्यन्ते स्म। सेवाव्रतिभ्यः आरम्भे योग्यं प्रशिक्षणं सः ददाति दापयति स्म। अनन्तरं तेषु एकैकस्य सामर्थ्यवर्धनं कथं भवेत् तथा चिन्तनं करोति स्म, प्रेरणां ददाति स्म, मार्गदर्शनं करोति स्म। तथैव अन्यः कश्चन ज्येष्ठः, यथा भवता उक्तं, मान्यः न कृष्णप्प महोदयः। सः राष्ट्रीय स्वयंसेवक संघस्य ज्येष्ठः प्रचारकः अपि। तस्य अध्ययने महती आसक्तिः। साहित्यं सर्वं बहु सम्यक् अधीतवान् आसीत्। अस्माकं शास्त्राणामपि तस्य समीचीनः परिचयः आसीत्। परम्परा विषये तेषां तस्य महोदयस्य महती श्रद्धा आसीत्। अहं ततः अपि महती प्रेरणां प्राप्तवान्। गच्छता कालेन अस्माकं संस्कृतकार्यं संस्कृतभारती नाम्ना प्रथितम् अभवत्। तस्याः संस्कृतभारत्याः राष्ट्रीयः अध्यक्षः आसीत् मान्यः कुरु सूर्यनारायण राव महोदयः। तस्यापि विशिष्टं व्यक्तित्वं, विशिष्य रामकृष्णविषये, विवेकानन्दविषये तस्य महत् अध्ययनमासीत्। सामाजिककार्येषु अत्यन्तं निरतः सः। अस्मादृशेभ्यः बहुभ्यः सः महतीं प्रेरणां दत्तवान्। अतः विशिष्य
एतेभ्यः त्रिभ्यः मया महती प्रेरणा प्राप्ता अस्ति। संस्कृतसम्भाषणान्दोलनस्य अथवा संस्कृतभारत्याः प्रप्रथमम् अथवा प्रधानं कार्यं संस्कृतसम्भाषणशिबिरम् आसीत्। 10 दिनात्मकं शिबिरम्। संस्कृतसम्भाषणशिबिरस्य महत्त्वं, तस्य प्राधान्यं किञ्चित् उपस्थापयति वा? अस्माकम् आन्दोलने सम्भाषणशिबिरस्य अत्यन्तं महत्त्वमस्ति। सम्भाषणशिबिरे वयं किं कुर्मः इत्युक्ते 10 दिनाभ्यन्तरे ये भागं गृह्णन्ति तेषां मुखात् कानिचित् वाक्यानि वयं वाचयामः। वयं जानीमः 10 दिनाभ्यन्तरे वयं कानपि पण्डितान् कर्तुं न शक्नुमः इति वयं सम्यक् जानीमः। किन्तु सम्भाषणं किं करोति इति चेत् जनानां मनसि संस्कृतस्य विषये याः मिथ्याभावनाः रूढाः सन्ति ताः भावनाः दूरीकरोति। यथा जनानां मनसि संस्कृतं न जीवति, तथैव संस्कृतं कस्यचित् वर्गस्य भाषा अथवा संस्कृतं केवलं मन्दिरस्य संस्काराणां च भाषा, तथैव संस्कृतम् अत्यन्तं कठिना भाषा इत्येवमादयः दुर्भावनाः सन्ति। सम्भाषणशिबिरेषु वयं यत्किञ्चित् सम्भाषणं यदा पाठयामः तत्र ये भागं गृह्णन्ति तेषां मनस्तः एताः दुर्भावनाः अपगच्छन्ति। कथमिति चेत् ते यदा 10-15 वाक्यानि संस्कृतेन वक्तुं समर्थाः भवन्ति, गृहमपि गत्वा वदन्ति, तदा संस्कृतस्य जीवद्रूपं ते दर्शयन्तः भवन्ति। तदा तु संस्कृतं न जीवति इति कोऽपि वक्तुमेव नार्हति। पुनः शिबिरेषु वयं जाति मतादि भेदं विना ये उत्सुकतया आगच्छन्ति तान् सर्वानपि पाठयामः एव। अतः सा दुर्भावना अपि अपगच्छति। पुनः संस्कृतं कठिनम् इति यः भ्रमः अस्ति सः भ्रमः अपि एतादृशं सम्भाषणं श्रुत्वा अपगच्छति। अतः सम्भाषणशिबिरस्य महत्त्वभूतं फलं किमिति चेत् दुर्भावनानाम् अपाकरणं, तथैव संस्कृतविषये आसक्तिनिर्माणम्। एतदत्यन्तं महत्त्वभूतम् अस्ति। संस्कृतभारत्याः कार्यं यथा विशिष्टं, जनादरपात्रम्, अनुकरणयोग्यं, तथैव पत्रिका सम्भाषणसन्देशः भाषाभ्यासदृष्ट्या, ज्ञानवृद्धिदृष्ट्या, मनोरञ्जनदृष्ट्या च पत्रिका उपकारिका भवेदिति धिया आरम्भः आसीत्। इदानीमपि वयं पठामः, नाम 34 वर्षाणि अभवन्। किञ्चित् कालं सम्पादकः अपि आसीत्। पत्रिकाविषये, पत्रिकापठनविषये किञ्चित् उपस्थापयतु इति प्रार्थना। समीचीनं। वस्तुतः अस्माकं सम्भाषण आन्दोलनस्य आरम्भकर्तॄणां मनसि आदौ विचारः आसीत् पत्रिका प्रकाशनीया इत्येव। किन्तु तदा प्रश्नः आगतः आसीत्, वयं पत्रिकायाः आरम्भं कुर्मः चेत् के पठेयुः, तादृशाः पठितारः कुत्र सन्ति इत्येव प्रश्नः आगतः आसीत्। अतः ज्येष्ठानां सूचनां स्वीकृत्य आदौ पठितॄणां निर्माणम् अस्माभिः करणीयम् इति सङ्कल्पः कृतः। अतः सम्भाषणशिबिराणाम् आरम्भः कृतः। बहवः जनाः सम्भाषणं सम्यक् ज्ञातवन्तः। ततः अग्रिम अभ्यासं कर्तुं किं करणीयम् इति तेषां प्रश्नः आसीत्। अतः
आन्दोलनस्य आरम्भस्य प्रायः 20 वर्षाणाम् अनन्तरं वयं सम्भाषणसन्देश नाम पत्रिकायाः आरम्भं कृतवन्तः। अस्माकम् उद्देशः आसीत् भाषाभ्यासं ये कर्तुम् इच्छन्ति तेषां प्रगताभ्यासः अनया पत्रिकया भवेत् इति। तद् साधारणं कार्यं न। पुरातनानां विषयाणां संस्कृते निरूपणम् अत्यन्तं सुकरं, किन्तु प्रतिदिनं लोके यद्यत् सम्भवति तादृशानां वार्तानां तादृशानां विचाराणां सर्वेषां संस्कृतेन निरूपणं करणीयं, तदपि सरलभाषया लेखनीयं। प्राथमिकाः अभ्यासाः अभ्यासिनः यथा अवगच्छेयुः तया भाषया लेखनं करणीयं। पुनः तत्र अत्यन्तं सरलाः व्याकरणदोषादयः अपि न भवेयुः। पुनः पत्रिका आकर्षिका अपि भवेत्। पुनः पत्रिकायाः ग्राहकाः सहस्राधिकसङ्ख्यया भवेयुः। एवमस्ति चेदेव पत्रिकायाः सञ्चालनं कर्तुं शक्यते। एतान् सर्वान् अंशान् मनसि निधायापि अस्माभिः कश्चन उद्यमः आरब्धः। एतावन्ति वर्षाणि निर्विघ्नतया तस्याः पत्रिकायाः सञ्चालनं प्रवर्तमानमस्ति। यथा मया उक्तम्, एतेन कारणेन पठितॄणां संख्यायां वर्धनं जातमस्ति। न केवलं तावत् संस्कृतेन लेखनं कर्तुं समर्थानां लेखकानां संख्या अपि प्रवृद्धा अस्ति। न केवलं भारते, विदेशेषु अपि इदानीम् अस्माकं सम्भाषणसन्देशपत्रिकायाः वाचकाः सन्ति। तस्य आन्लैन् एडिशन् अपि उपलभ्यते। प्रायशः संस्कृतक्षेत्रे एतादृशी अन्या पत्रिका नास्ति इति वयम् अभिमानेन वक्तुं शक्नुमः। भवान् औद्योगिकदृष्ट्या कश्चन शिक्षकः न, नाम प्राथमिक प्रौढ उच्चस्तरीय विद्यालयेषु कुत्रापि दीर्घकालं न पाठितवान्। तथापि संस्कृतशिक्षणक्षेत्रे आदर्शः भवति भवान्। सरलसुबोध अभिनव संस्कृतप्रयोगकुशल अग्रणीः इति अखिलभारतीय अध्यक्षस्य गोपबन्धुमिश्रवर्यस्य कथनमपि अस्ति। प्रश्नः: संस्कृतशिक्षणक्षेत्रे कृतप्रयत्नाः इत्युक्ते सेवावृत्ति शिक्षणं, शिबिरोत्तरप्रयोगाः, एवं शिक्षकलोकान् उद्दिश्य किञ्चित् वदति चेत् उत्तमम्। भवता यदुक्तं तत् सत्यमेव। अहं कस्मिन्नपि स्तरे शिक्षकरूपेण नियुक्तः नाभवम्। अतः प्राथमिकविद्यालये वा, माध्यमिकविद्यालये वा, महाविद्यालये वा कुत्रापि अहं तादृशशिक्षणं न दत्तवान्। शिक्षकः नासमेव। किन्तु बहुभिः प्रकारैः बहूनां शिक्षणस्य अवसराः मया प्राप्ताः। बहूनां शिक्षकाणां प्रशिक्षणं कृतं, व्याख्यातॄणां प्रशिक्षणं कृतं, बहूनां शिक्षणस्य अवसरः लब्धः। एतेन अहं चिन्तयामि किमिति चेत्, शिक्षकत्वम् इति यदस्ति एतद् अत्यन्तं महत्त्वपूर्णं भवति। शिक्षकः सर्वदापि स्वस्य कार्यस्य गौरवं यदस्ति तद् न विस्मरेत्। तेन प्राथमिकविद्यालयस्तरे पाठ्यमानं भवतु, माध्यमिकविद्यालयस्तरे अथवा अग्रिमस्तरे यत्र कुत्रापि सः पाठनं करोतु, पाठनस्य गौरवं तेन न विस्मर्तव्यम्। पाठनम् इति यदस्ति एतदेकम् अत्यन्तं पुण्यदायकं महत् कार्यं। यः छात्रः विवेकरहितः भवति, ज्ञानरहितः भवति, तस्य शिरसि ज्ञानस्य उत्पादनमस्ति किल,
ज्ञानस्य विकसनमस्ति एतदेकं महत् कार्यमस्ति। तं संस्कृतशिक्षकेषु सर्वदा एतत् निवेदनं कर्तुम् इच्छामि, भवन्तः कस्मिन्नपि स्तरे पाठयन्तु नाम, किन्तु भवद्भिः छात्राणां मनसि संस्कृतस्य विषये प्रीतिः उत्पादनीया। छात्राः किमर्थं संस्कृतं पठेयुः? केवलं परीक्षासु अधिकान् अंकान् स्वीकर्तुम् एतदेकं साधनम् इति मत्वा संस्कृतं गृह्णन्ति वा? कदाचित् तेन उद्देशेन आगतवन्तः स्युः नाम, किन्तु तादृशानामपि बालानां मनसि संस्कृतविषये रुचिनिर्माणं करणीयम्, संस्कृतविषये प्रीतिनिर्माणं करणीयम्। अग्रे ते बालाः यत्र कुत्रापि गच्छेयुः, यत्किमपि पठेयुः, अस्माकं समीपम् आगताः सर्वेपि बालाः अग्रे संस्कृतमेव पठेयुः इति अस्माभिः अपेक्षापि न करणीया। तद् न शक्यमपि। तान् उद्दिश्य एवं भावनां निर्मातुं शक्नुमः। भवतां भाविनि काले क्षेत्रं यत्किमपि अन्यद् भवतु, तेन सह संस्कृतमपि वयं नयेम। संस्कृतात् किञ्चित् स्वीकृत्य अस्माकं जीवनं समृद्धं कुर्याम। जीवनस्य अन्तपर्यन्तमपि संस्कृतम् अस्माभिः सह भवेत्, तादृशं चिन्तनं तेषां भवेत्। तथा प्रीतिं वयम् उत्पादयामः चेत् वयं संस्कृतशिक्षकाः स्मः यत् तत् सार्थकम् इति अहं चिन्तयामि। स्वाध्यायं स्वयम् आचरति भवान् इति भवतः रचनाः एव सूचयन्ति। स्वजीवनानुभवात् प्रकाशिताः बहवः ग्रन्थाः वर्तन्ते भवतः एव भाषायां वदामः चेत् धर्मकर्म संयोगवशात् निःसृताः रचनाः। उदाहरणं बहु सन्ति। एवं सरलया भाषया, ललितया, मधुरया भाषया एते वाचकान् आकर्षन्ति। एतस्मिन् विषये एकं लघु अवलोकनं स्वयं करोति चेत्, संस्कृतभाषयापि आधुनिकसाहित्यस्य निर्माणं करणीयम् इति अस्माकं संकल्पना आसीत्, इच्छा आसीदेव। वयं यदि अन्याः भारतीयभाषाः पश्यामः चेत्, मलयाळभाषा स्यात्, कन्नडभाषा स्यात्, मराठीभाषा स्यात्, अन्यासु सर्वासु भाषासु समकालिकं साहित्यम्, आधुनिकं साहित्यं कथं निर्मीयमाणमस्ति? संस्कृते पश्यामश्चेत् तादृशस्य साहित्यस्य निर्माणं न्यूनतया प्रवर्तमानम् आसीत्। यद्यपि निर्माणम् अस्ति, किन्तु प्रायशः प्राचीनया तया महाकाव्यलेखनशैल्या एव लेखनं प्रवर्तमानम् आसीत्। अस्माभिः चिन्तितम् आधुनिकरीत्या अपि तादृशग्रन्थानां निर्माणं करणीयम् इति। तस्य निर्माणं करणीयं चेत् प्रथमं तस्य अध्ययनम् अपेक्षितम्। अतः इदानीं यद्यद् निर्मितमस्ति तस्य सर्वस्य अध्ययनं करणीयं। तदर्थं स्वाध्यायः इति भवता यदुक्तं, तत्र वयं लग्नाः अभवाम। यद्यद् निर्मितमस्ति तस्य सामान्यज्ञानं वा भवेत् अस्माकम्। अतः निरन्तरं तया दृष्ट्या अध्ययनादिकं कृतं। तदनन्तरं नूतनतया सर्जनस्य आरम्भः कृतः। आधुनिकः समाजः एतत् मनसि निधाय अत्र यद्यद् प्रवर्तते एतान् अंशान् एव स्वीकृत्य आधुनिकशैल्या, अन्यासु भाषा यथा प्रवर्तते तथैव आधुनिकशैल्यापि साहित्यस्य निर्माणं कर्तुं प्रयत्नः कृतः। तस्मिन् प्रयत्नेपि पुनः भाषायां दोषाः न भवेयुः, नूतनशैल्या निर्माणं करणीयम्। एतत् सर्वं मनसि निधाय आकर्षकरूपेणापि भवेत्, एतत् सर्वं मनसि निधाय प्रयत्नः कृतः। भिन्नभिन्नप्रकारेण, यथा
अन्यासु भाषासु गीतानि भवन्ति, संस्कृतेपि तादृशगीतानि सृष्टानि, कथाः भवन्ति, तथा संस्कृतेपि कथाः लिखिताः, उपन्यासाः नोवेल्स् इति यद् वदन्ति तादृशम् अन्यभाषासु बहु अस्ति। संस्कृते आधुनिकशैल्या लिखिताः एतादृशाः उपन्यासाः कुत्र सन्ति? अतः तादृशानां निर्माणार्थमपि प्रयत्नः कृतः। एवं साहित्यस्य विविधप्रकारेषु नूतनतया सर्जनं कर्तुं कश्चन प्रयत्नः अस्माभिः कृतः। संस्कृतेन सम्भाषणं स्वकार्यस्य प्रधानं विषयं कृत्वा पूर्वमुक्तम् 1980तमे वर्षे कार्यम् आरब्धम्। तदेव कार्यं सम्भाषणान्दोलनं नाम्ना सर्वत्र प्रसरत् अस्ति। विविधाः संस्थाः, बहवः कार्यकर्तारः च तस्मिन् कार्ये पूर्णतः प्रवृत्ताः दृश्यन्ते। संस्कृतसम्भाषणे जनानां प्रवृत्तिः यदा न दृश्यते स्म तस्मिन् काले संस्कृतभारत्या अथवा हिन्दुसेवा प्रतिष्ठानेन एतत् कार्यम् आरब्धम्। एतस्य परिणामतः एव संस्कृतेन सम्भाषणं नाम कश्चन विशेषविषयः न अपि तु सामान्यः सहजः कश्चन विषयः इति भावः इदानीं देशे बहुत्र दृश्यते। विविधाः कल्पनाः साकारीकृताः। एतस्मिन् सन्दर्भे विशिष्य संस्कृतसप्ताह आचरणवेलायां संस्कृतजगतः पुरतः दातुं सन्देशः कः? भवता यदुक्तं तत् पूर्णतः सत्यमेव। यदि आन्दोलनस्य आरम्भदिनानि वयं स्मरामः तदा संस्कृतेन सम्भाषणम् इति तु अत्यन्तं नूतनः कश्चन विषयः आसीत्। यदि द्वित्राः संस्कृतेन सम्भाषणं कुर्वन्ति सर्वे आश्चर्यमिव तान् पश्यन्ति स्म। सौभाग्यवशात् इदानीं तादृशी स्थितिः नास्ति। सहस्राधिकाः जनाः नित्यव्यवहारे संस्कृतेन व्यवहारं कुर्वन्ति अत्यन्तं सहजतया। अनेकेषु गृहेषु मातृभाषारूपेणापि संस्कृतम् अस्ति इति येषु दिनेषु वयं द्रष्टुं शक्नुमः। अतः आन्दोलनस्य कारणतः निश्चयेन संस्कृतसम्भाषणकर्तॄणां संख्या प्रवृद्धा जाता अस्ति। संस्कृतं सर्वत्र प्रसृतम् अस्ति। अहं झटिति स्मरामि, गते सप्ताहे एव मध्यप्रदेशस्य विधानसभायां कश्चन मन्त्री शिक्षणमन्त्रिणम् उद्दिश्य संस्कृतेन प्रश्नं कृतवान्। सः मन्त्री अपि तस्य उत्तरं संस्कृतेन एव दत्तवान्। एतद् वयं प्रायः 20 वर्षेभ्यः पूर्वम् ऊहामपि कर्तुं न शक्तवन्तः। तादृशं परिवर्तनम् इदानीं जातमस्ति। अतः संस्कृतसम्भाषणम् इदानीं सर्वत्र सर्वस्मिन् स्तरे सर्वेषां बहूनां मुखे आगतमस्ति। एतेन वयम् अत्यन्तं सन्तोषम् अनुभवामः। संस्कृतभारत्याः कार्यं भारते तु सर्वेषु राज्येषु, न केवलम् एतावत् अनेकेषु विदेशेषु अपि संस्कृतकार्यं प्रवर्तमानमस्ति। सम्भाषणशिबिराणि प्रवर्तमानानि सन्ति। संस्कृतसन्देशः अनेक देशान् प्रति गतः अस्ति। अस्मिन् अवसरे एतत् अस्माभिः चिन्तनीयमस्ति। एकया दृष्ट्या एतत् सर्वं बहु समीचीनं, तथापि अस्माभिः करणीयम् इतोपि बहु अस्ति। लक्षशः जनान् वयं पाठितवन्तः इति चिन्तयेम, तथापि यदि आहत्य देशस्य जनसंख्यां स्वीकुर्मः चेत् अस्माभिः कियन्तः पाठिताः? बहु न्यूनाः एव। अतः अस्माभिः देशस्य कोणं प्रति गन्तव्यमस्ति, सर्वत्र गन्तव्यमस्ति, विदेशेषु अपि गमनं करणीयमस्ति। संस्कृतासक्ताः ये सन्ति ते समग्रे जगतीतले सन्ति।
अतः संस्कृतासक्ताः ये सन्ति तेषां सर्वेषाम् आसक्तेः उपशमनम् अस्माभिः करणीयमस्ति। अतः अस्माभिः यद् कृतमस्ति तदत्यन्तं न्यूनमेव, इतोपि बहु करणीयमस्ति। तद् अस्मादृशैः पञ्चशैः कैश्चिदेव जनैः कर्तुं शक्यं नास्ति। अतः सर्वः अपि संस्कृताभ्यासी संस्कृतछात्रः, अहम् अन्यान् अपि संस्कृतं पाठयामि, संस्कृतस्य विस्तारणं कर्तुम् अहं कार्यकर्तृत्वं वहामि इति चिन्तनं कुर्यात्। तादृशी प्रेरणां सर्वेपि प्राप्नुवन्तु इत्येव अस्माकम् अपेक्षा। इदानीं कार्यकर्तॄणां विषये भवता उक्तं। भवान् भवतः यौवनकालादारभ्य इत्युक्ते चतुर्णाम् आश्रमाणाम् अपि तत्र ब्रह्मचर्यं, गृहस्थाश्रमः, वानप्रस्थम्, इदानीं वानप्रस्थे अस्ति, एवं सम्पूर्णसमर्पणं कृतवान् अस्ति। संस्कृतभारत्याः कृते समर्पितवान् अस्ति। एवं लेखनं पठनम् एतत् प्रचलति अपि। भवान् एव पूर्वं यत्र कुत्रापि उक्तवान् अस्ति, किं किं न साधयति कल्पलते एव भाषा, तत्र परिवर्तनं कृत्वा एवम् उक्तवान् अस्ति। एवं कार्यकर्तारः बहवः सन्ति। अहमपि किञ्चित् कालं कार्यं करोमि इति प्रेरणया तिष्ठन्तः सन्ति। अन्ये कार्यक्षेत्रे सन्ति, तान् उद्दिश्य किञ्चित् एकं वदति चेत् उत्तमं। निश्चयेन संस्कृतछात्राः स्युः, संस्कृतशिक्षकाः स्युः, अन्ये वा स्युः, प्रथमम् अस्माभिः सम्यक् संस्कृतज्ञानं प्राप्तव्यम्। छात्रेषु निवेदनमस्ति, छात्रदशायां सर्वं विस्मृत्य यावत् शक्यं तावत् अध्ययनं करणीयम्। अन्यत् सर्वं विस्मृत्य, शिक्षकाः सन्ति चेत् तान् निवेदयामि, वयं वास्तविकरूपेण उत्तमाः शिक्षकाः भवेम। उत्तमाः शिक्षकाः किं कुर्वन्ति इति चेत् यत् पाठयन्ति तद् सम्यक् ज्ञात्वा पाठयन्ति। उत्तमः शिक्षकः स्वयं अज्ञात्वा न पाठयति। अतः शिक्षकेण सर्वेणापि पाठनात् पूर्वं सम्यक् पूर्वसज्जता करणीया। उत्तमस्य शिक्षकस्य लक्षणं तदस्ति। सम्यक् पूर्वसज्जतां कृत्वा गत्वा कक्षायां पाठनं सः कुर्यात्। तदकृत्वा तस्मिन् क्षणे यत् स्फुरति तस्य एव पाठनं सः करोति चेत् छात्राणां विषये तेन अन्याय्यम् आचरितं भवति। शिक्षकाः उत्तमाः शिक्षकाः भवेयुः। पुनः कार्यकर्तारः, कार्यकर्तॄन् उद्दिश्य वदामि, वयं वदामः वयं संस्कृतस्य सेवां कुर्मः। एतद् कदाचित् महत् वचनं भवति। अहं सर्वदापि वदामि, अहं संस्कृतस्य सेवां करोमि, सर्वं परित्यज्य करोमि, तथा किमपि नास्त्येव। वस्तुतः स्वस्य विकासार्थम् अहं यत्किञ्चित् करोमि। अहं यद्यत् कृतवान् एतत् सर्वमपि एकया दृष्ट्या अहं स्वस्य निमित्तमेव कृतवान्। परार्थं बहुत्यागं कृत्वा कृतवान् इत्यादि भवन्तः आदरेण वदन्ति, तथा किमपि नास्ति। अहम् अस्मिन् कार्ये सन्तोषं प्राप्तवान्, आनन्दं प्राप्तवान्, धन्यतां प्राप्तवान्। अतः स्वसन्तोषार्थम् अहम् एतत् कार्यं कुर्वन् अस्मि। एतेन संस्कृतस्यापि काचित् सेवा कृता भवति इत्यस्ति चेत् तद् मम भाग्यम्। अतः अहं संस्कृतस्य उद्धारार्थं प्रयत्नं करोमि, सेवां करोमि इत्यादि चिन्तनम् अकृत्वा कर्तव्यबुद्ध्या वयं यदि संस्कृतकार्यं कुर्यामः तर्हि धन्याः भवेम। एतद् अवश्यं करणीयम्। अतः सर्वेषु कार्यकर्तृषु निवेदनं, वयं सर्वेपि
स्वकर्तव्यबुद्ध्या संस्कृतकार्यं कुर्यामः। एतद् यदि वयं न कुर्यामः तर्हि के अन्ये कुर्युः? अस्माभिरेव इदं करणीयमस्ति। कर्तव्यबुद्ध्या अस्माभिः संस्कृतकार्यं करणीयम्। एतदेव मम निवेदनमस्ति। सन्तोषः अस्ति महोदय, एतदर्थं समयं दत्तवान् इति महान् आनन्दः। धन्यवादः। धन्यवादः भवतः।